आयुराशास्ते सुप्रजास्तमाशास्ते सजातवनस्यामाशास्ते उत्तरान्देव यज्ञामाशास्ते भूयोः विष्करणमाशास्ते दिव्यन्धामाशास्ते विश्वम्भृगमाशास्ते यदनेन हविषाशास्ते तदस्यात् तदध्यात् तदस्मै देवानासन्तान् तदग्निर्देवो देवेभ्यो वदते वयमग्नेर्मानुषाः इष्टं च वेदं च उभेत नो द्यावापृथिवी अगोहसस्तादात् इह गदर्वामस्येदं च नमो देवेभ्यः श्री उमापार्थिवेश्वर स्वामी देवता प्रीत्यर्थ उमापार्थिवेश्वरं पंचामृतैस्तपयिष्ये तरंग आशावन्धद्रव्य देवताराधनं करिष्ये अस्य श्री पंचद्रव्य देवता महामन्त्रस्य गौतमवामदेव परमेष्ठे प्रजापति विश्वामित्रार्यः सोमो वागरवर विश्वे देवाः सवितानो देवताः गायत्रीष्णानुष्टुभ्रहदे पंचगस्यन्तांसि पंचद्रव्य देवता प्रसाद सिद्ध्यर्थे पंचद्रव्य देवताराधने योगः ओम तत्पुरुषाग्रत्महे महादेवाग्धीमहि तन्नारुद्रप्रचोदयात् स्वसमेत विश्वरस्तामृष्टियं भवावादस्य संगते क्षीरे सोममावाहयामि ओम घोरेभ्यः घोरवर्धनेभ्यः सर्वेभ्यः सर्वसर्वेभ्यः नमस्ते स्त्रोत्रूपेभ्यः धिक्रावन्नाकारसन्तिष्ठारश्वस्य वाजनः सर्वनामखाकल्पन आयोगोषदार्शनो दाध्येनि वायुमावाहयामि ओम सत्योदातं प्रपद्यामि सत्योदाताय नमो नमः भवे भवे नाथ भवे भवस्वान् भवोद्भवाय नमः ओम शुक्रमसज्जोदरसदेवावस्त्रविदात्मनात्मच्छत्रेण वधित्रेण वसो सूर्यस्य रश्मिभिः आज्ञेन विमावाहयामि ओम वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमः रुद्राय नमः कालाय नमः कलविकरणाय नमः बलविकरणाय नमः बलाय नमः बलप्रबोधनाय नमः सर्वभूतनमनाय नमः मनोहन्मनाय नमः मधुवातार्ताय मधुक्षणसिन्धवः आद्धीर्नसन्त्वषधीः मधुरक्तमुतोषसे मधुमत्पार्थिवगोर्धः मधुर्गौरस्तनः पिता मधुमान्नो वनस्पतिर्मधुभागो अस्तु सूर्यः माद्धीर्गावो भवन्तरः मधुर्नि विश्वान् देवानावाहयामि ओम ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर् ब्रह्मणोऽधिपतिर् ब्रह्मा शिवो मे ओम स्वादस्तवस्तुदिव्याय विद्मने स्वादरिद्रागुभवीतु नाम्ने स्वादरमित्राय वरुणाय वागवे बृहस्पतये मधुमाम् अदाभ्यः शर्करायां सवितारमावाहयामि पंचद्रव्यदेवताभ्यो नमो नमः नं पृथिवीतत्त्वात्मने गन्धं परिकल्पयामि हम आकाशतत्त्वात्मने पुष्पं परिकल्पयामि यं वायुस्तत्त्वात्मने धूपं परिकल्पयामि नं तेजस्तत्त्वात्मने दीपं दर्शयामि मम अमृतत्वात्मने वृन्निवेदनं परिकल्पयामि सं सर्वतत्त्वात्मने ताम्बूलान् सर्वोपचारान् समर्पयामि अनेन पंचोपचारभूतेन भगवान् सर्वात्मकं श्री पंचद्रव्यदेवता सुप्रीता सुप्रसन्ना भवतो रंग पंचवक्त्रध्यानं ध्यायामि पुरुषं भक्तमघोरं मुखमेव च सत्यादानं वामदेव मीशानं मनसा मम ततः सत्यादातं प्रपद्यामि आसनं समर्पयामि सत्यादाताय वै नमो नमः पादयोः पाद्यौ समर्पयामि भवे भवे नाथ भवे भवस्वात् हस्तयोः अर्घ्यौ समर्पयामि भवोद्भवाय नमः मुखे आचमनीयो समर्पयामि वामदेवाय नमः स्नानम् स्थान ऊर्ध्वधातना महेरणागतिष्ठते योमश्रवतमोरधस्तस्य भार्यरेहणः शिशेव मातरः तस्मारङ्गमां भोगशिक्षया गतिन्वथा आपोदनयथा जनः ॐ आप्यायस्व समेधिते विश्वदस्वामवृष्णयम् भवावादस्य सङ्गथे गोक्षीरधामं देवेश गोक्षीरेण वयाकृतो स्नपनं देव देवेश गृहाण शशिशेखर उमापार्थिवेश्वर स्वामिने नमो नमः क्षीरस्नानं समर्पयामि क्षीरस्नानानन्तरं ततः शुद्धोदकम् क्षीरस्नानं समर्पयामि स्नानानन्तरं शुद्धोदकस्नानं समर्पयामि स्नानानन्तरं दधिस्नानम् ओम दधिक्रावण्णा अकारसन्निष्णारश्वस्य वाजनः सुरभिरामखाकरत्मण आयोगोषदारशर दध्नाथैव यादे वस्नपनं गृगितेरव गृहानसन्धो गद्दत्तं प्रसन्नो मे भावाव्यय उमापार्थिवेश्वर स्वामिने नमो नमः दधिस्नानं समर्पयामि दधिस्नानानन्तरं शुद्ध आचमनीयं समर्पयामि शुद्धोदकस्नानं समर्पयामि स्नानानन्तरं शुद्धाचमनीयं समर्पयामि ओम शुक्रमसज्जोदरसदेवस्य विदात्मनात्मच्छत्रेण वसो सूर्यस्य रश्मिभिः
सर्पिषादेव देवेश स्नपनं गृहते तव मृत्युञ्जय गृहाणे तव श्रद्धया सुरसत्तम उमापार्थवेश्वर स्वामिने नमो नमः आज्य स्नानं समर्पयामि स्नानानन्तरं शुद्धोदकस्नानं समर्पयामि स्नानानन्तरं शुद्धागमनीयं समर्पयामि ततः मधुस्नानम् ॐ मधुवातार्तागते मधुक्षरसिद्धवः माध्वीर्न सन्तोषधीः मधुनक्तमुतोषसि मधुमरुकार्थमकोर्दः मधुद्यौरस्तनः पिता मधुमान्नो वनस्पतिर्मधुमागो अस्तु सूर्यः माध्वीर्गावो भवन्तनः इदं मधुमया दत्तं तमतुष्टियर्थमेव च गृहाणजम्भोः कृपया मम शान्तिप्रदो भव श्री उमापार्थवेश्वर स्वामिने नमो नमः मधुस्नानं समर्पयामि मधुस्नानानन्तरं शुद्धोदकस्नानं समर्पयामि स्नानानन्तरं शुद्धागमनीयं समर्पयामि ॐ स्वादस्त्वमस्मि दिव्याग्निर्मणे स्वातरिन्द्रागसहवीतनाम्ने स्वातर्मित्रागवर्णागवागवे बृहस्पतये मधुमाङ्गदाभ्यः स्थितगादेव देवेश श्रवणं गृहदेवः गृहाणशम्भोः कृपया मम शान्तिप्रदो भव गृहाणरुद्र सर्वज्ञ सुप्रसन्नो भव प्रभो उमापार्थवेश्वर स्वामिने नमो नमः शर्करोदकस्नानं समर्पयामि स्नानानन्तरं शुद्धोदकस्नानं समर्पयामि स्नानानन्तरं शुद्धागमनीयं समर्पयामि पञ्चामृतस्नानानन्तरं गन्धोदकाद्यै स्नपयिष्ये प्रथमतः गन्धोदकस्नानम् ॐ अप्सरस्सु यो गन्धो गन्धर्वेषु जगत्यशः दैवो यो मानुषो गन्धः समा गन्धः सुरभिर्दुषदा श्री उमापार्थवेश्वर स्वामिने नमो नमः गन्धोदकस्नानं समर्पयामि स्नानानन्तरं पुष्पोदकस्नानम् ॐ व्योमां पुष्पं मेरा पुष्पवान् प्रजावान् पुष्पवान् भवति चन्द्रमा वा अपां पुष्पम् पुष्पवान् प्रजावान् पुष्पवान् भवति पुष्पावतीः प्रसूवतीः फलनेरफलावता अश्वायवसर्पणेर्वीरुधत्वारविष्णवः उमापार्थवेश्वर स्वामिने नमः पुष्पोदकस्नानं समर्पयामि ततः फलोदकं यों याः फलनीर्या फला पुष्पायास्त पुष्पिणीः बृहस्पतिप्रसूतास्तानो मञ्जन्मगोहसः श्री उमापार्थवेश्वर स्वामिने नमो नमः या फलनीर्या फला पुष्पायास्त पुष्पिणीः बृहस्पतिप्रसूतास्तानो मञ्जन्मगोहसः उमापार्थवेश्वर स्वामिने नमो नमः नारिकेलफलोदकस्नानं समर्पयामि स्नानानन्तरम् अक्षतोदकम् ॐ आगणेते परागणे दुर्वारोहन्त पुष्पिणीः हृदाष्टकुण्डलीगानसमुद्रस्य गृहा इमे उमापार्थवेश्वर स्वामिने नमो नमः अक्षतोदकस्नानं समर्पयामि ततः सुवर्णोदकस्नानम् ॐ तत् सुवर्णगो हिरण्यमभवत् तत् सुवर्णस्य हिरण्यस्य जन्म य एव गो सुवर्णस्य हिरण्यस्य जन्म वेद सुवर्ण आत्मना भवति श्री उमापार्थवेश्वर स्वामिने नमो नमः सुवर्णोदकस्नानं समर्पयामि ततः बिल्वोदकम् ॐ मानो महान्तपदमान अर्धकं मान औक्षन्तपदमान अक्षतो मानोवधीः पितरं मोदमातरं भ्रजामानस्तनवारुद्रनीरिषः उमापार्थवेश्वर स्वामिने नमो नमः बिल्वोदकेन स्नपयामि ततः भस्मोदकम् मानस्तोकेतनये मान आविशमानो गोशमानो अश्वेशनीरिषः वीरान्मानोरुद्रभावगावधीरहविष्मन्दो नमसा विधेमदे उमापार्थवेश्वर स्वामिने नमः भस्मोदकेन स्नपयामि ततः दूर्वोदकस्नानम् काण्डात्तरोहन्ति परशः परि एवानादोर्वे प्रतनसहस्रेण शतेन च उमापार्थवेश्वर स्वामिने नमो नमः दूर्वोदकस्नानं समर्पयामि ततः रुद्राक्षोदकस्नानम् ओम त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमबन्धनान् मृत्योर्मुक्षीयमामृतात् श्री उमापार्थवेश्वर स्वामिने नमो नमः रुद्राक्षोदकस्नानं समर्पयामि स्नानानन्तरम् इक्षुरसस्नानम् ओम स्वाद्वीत्वा स्वादना तीव्रेण अमृतामृतेन मधुमतीं मधुमता उमापार्थवेश्वर स्वामिने नमो नमः इक्षुरसस्नानं समर्पयामि ततः नवरत्नोदकस्नानम् ओम सहिरत्नानि दास्पुष्ये सुमातसविदाभगः तं भागं जत्रमीमहे श्री उमापार्थवेश्वर स्वामिने नमः नवरत्नोदकस्नानं समर्पयामि ततः द्राक्षाफलरसस्नानम्
ओम सत्योदातं प्रपद्यामि सत्योदाताय वै नमो नमः भवे भवेनाथ भवे भवस्त्वमां भवोद्भवाय नमः श्री उमापार्थेश्वर स्वामिने नमो नमः द्राक्षाफलरसस्नानं समर्पयामि ततः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमः रुद्राय नमः कालाय नमः कलविकरणाय नमः बलविकरणाय नमः बलाय नमः बलप्रमथनाय नमः सर्वभूतनमनाय नमो वनात्मनाय नमः उमापार्थेश्वर स्वामिने नमो नमः खर्जूरफलरसस्नानं समर्पयामि ततः कस्तूरीसलिलस्नानं घोरेभ्यः घोरघोरधरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यः नमस्ते स्तोत्ररूपेभ्यः उमापार्थेश्वर स्वामिने नमो नमः कस्तूरीफलसलिलस्नानं समर्पयामि तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् उमापार्थेश्वर स्वामिने नमो नमः जम्बूफलरसस्नानं समर्पयामि ईशान सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर् ब्रह्मणोऽधिपतिर् ब्रह्मा शिवो मे अस्तु सदा शिवो श्री उमापार्थेश्वर स्वामिने नमो नमः आम्रफलरसस्नानं समर्पयामि ईशान सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर् ब्रह्मणोऽधिपतिर् ब्रह्मा शिवो मे सदा शिवो आम्रफलरसस्नानं समर्पयामि ततः हरिद्रोदकम् ओम अतर्देवागंधर्वामनश्यास्तेषां सर्वभूतानां माता मेदिनी महता महिषा वित्री गायत्री जगद्गुरुवी पृथ्वी बहला विश्वा भूता का तामा काया सा सत्येत्यमते देवशिष्टा श्री उमापार्थेश्वर स्वामिने नमो नमः हरिद्रोदकस्नानं समर्पयामि ततः उमापार्थेश्वरम् अब्लिङ्गादिमन्त्रैः मलापकर्षणस्नानं कारयिष्ये ओम आपोहिष्ठावयाभवस्तान ऊर्जेर्धारणा महेरणागरक्षसे यावश्रवतमानसस्तस्य भारगदेहनः उषते नव मातरः तस्मा अरङ्गमामभोगस्य क्षया विद्वथा आपोदनगधानः आपो वा इदगो सर्वं विश्वाभूता